ज्ञातृत्वं हि ज्ञानक्रियाकर्तृत्वं तच्च विक्रियात्मकं जडं विकारिद्रव्य अहंकारग्रंथिस्थं विक्रिये साक्षिणि चिन्मात्रात्मनि असंयोगं भवति दृश्यधीनसिद्धत्वादेव रूपादेव कर्तृत्वादेर्नात्मधर्मत्वम्। अयं ग्रन्थः इदानीं ज्ञातृत्वं नाम ज्ञानाश्रयः, ज्ञानं हि क्रिया, आश्रयत्वं च कर्तृत्वं, ज्ञानक्रिया कर्तृत्वं। तच्च ज्ञातृत्वं विक्रियात्मकम्। विक्रियात्मकम् इत्यस्य अर्थः विकारात्मकम् इत्यर्थः। विक्रियात्मकं जडं किं भवति? विक्रियात्मकत्वादेव जडं। यत् विकारस्वरूपं तत् जडं भवति। चैतन्यं विकारस्वरूपं न भवति, अतः न जडम्। धर्मभूतज्ञानं विकार आस्पदं भवति, तदपि जडम्। नित्यविभूतिः परिणामास्पदं भवति, अतः नित्यविभूतिरपि जडम् इति परे ब्रूयते। परन्तु धर्मभूतज्ञानं परिणामभागपि जडं न भवति, अजडम् इति अस्माकं सिद्धान्तः। नित्यविभूतिविषये तु पक्षद्वयं वर्तते। नित्यविभूतिः स्वप्रकाशः इति केचिदाचार्याः, नित्यविभूतिः परप्रकाशः इति अन्ये आचार्याः। परन्तु धर्मभूतज्ञानं विकारात्मकं किल, तथापि धर्मभूतज्ञानस्य अस्माकं पक्षे अजडत्वं स्वीक्रियते। तत् कथम् इति प्रश्नः भवति। इदानीम् अद्वैतिनां पक्षः उच्यते, अस्माभिः श्रुतिसिद्धत्वात् धर्मभूतज्ञानस्य प्रज्ञात् तस्मात् पश्चात् पुराणी इति प्रसरणं धर्मभूतज्ञानस्य श्रुतिसिद्धं स्वीक्रियते। विक्रियात्मकं जडं ज्ञातृत्वं विकाररूपं। कथं चेत् को नाम विकारः? पूर्वम् अविद्यमानत्वे सति इदानीं विद्यमानः यः धर्मः भवति सः विकारः इति। घटत्वं घटो विकारः इति। घटत्वं पूर्वं हृदि अविद्यमानो धर्मः, इदानीं विद्यमानः, अतः घटत्वं विकारः। घटत्वावस्थावेशेण घटः विकारः भवति। एवञ्च ज्ञातृत्वमपि सर्वदा न भवति खलु। कदाचित् अयं ज्ञाता भवति, कदाचित् ज्ञाता न भवति। विक्रियात्मकं जडं यतः इदं विकाररूपं जडस्वरूपम्, अत एव कुत्र अस्ति? विकारिद्रव्ये वर्तते। विकारस्तु विकारिद्रव्ये भवति। घटत्वं विकारः, कपालत्वं विकारः, विकारिद्रव्ये मृद्द्रव्ये वर्तते। तद्वत् विकारिद्रव्य अहंकार ग्रंथिस्थं। विकारिद्रव्यम् अहंकारम्, अहंकार ग्रंथिस्थं। ग्रन्थिशब्दस्य अर्थः तत्र सुतप्रकाशिकायां कः वर्तते? सर्वभ्रममूलत्वात् ग्रन्थिरित्युक्तं। ग्रन्थिर्नाम बन्धस्य अशैथिल्यकरः ग्रथनविशेषः। एवं अहङ्कारस्य सर्वभ्रममूलत्वात् ग्रन्थिरित्युक्तं। एतद्विरोधीरूपमाह अविक्रिये। तत्र ग्रन्थिर्नाम बन्धस्य अशैथिल्यकरः ग्रथनविशेषः। ग्रन्थिर्नाम बन्धस्य अशैथिल्यकरः ग्रथनविशेषः इति उत्तमस्माभिरपि ग्रन्थिशब्दार्थः कश्चित् उक्तः वर्तते। तत्त्वटीकायां तु ग्रन्थिशब्दार्थः नोक्तः। अयम् आशयः, ग्रन्थिः इति शब्दः कुत्र प्रयुज्यते? यत्र
वस्तुद्वयस्य वस्तुत्रयस्य वा योजनं भवति तत्रैव ग्रन्थि इति शब्दः अस्ति। एकस्मिन्नेव तन्तौ ग्रन्थिः इति प्रयोगः वर्तते खलु, यज्ञोपवीते ग्रन्थिः इति शब्दः। तत्र एकस्मिन्नेव तन्तौ वर्तते किल इति तन्तुः एकः भवति, तथापि तन्तुः एकः भवति चेदपि तत्र द्वित्वम् अस्माभिः सम्पाद्यते। कोणद्वयस्य एकत्र स्थापनेन द्वित्वं सम्पाद्यते। तद्वत् प्रकृते ज्ञातृत्वम् अहङ्कारग्रन्थिस्थम् तत्त्वप्रकाशिकाचार्यैः उक्तं सर्वभ्रममूलभूतः अहङ्कारः, अतः अहङ्कारः ग्रन्थिरित्युच्यते। वस्तुतः तत्त्वप्रकाशिका अभिप्रायोऽपि अयं वर्तते। ग्रन्थिः नाम केवल अहङ्कारः ग्रन्थिः न भवति। केवल अहङ्कारः अन्तःकरणं तत् चैतन्यविभक्तः अविद्यायाः परिणामः, तेन भ्रमः न भवति, तस्य आश्रयत्वं नास्ति। केवलस्य शुद्धचैतन्यस्य अपि आश्रयत्वं नास्ति। न हि शुद्धचैतन्यं ज्ञातृत्वस्य आश्रयः, तर्हि किम्? अहङ्कारावच्छिन्नचैतन्यम् आश्रयः। अतः ग्रन्थिः शब्दः प्रयुक्तः। अहङ्कारविशिष्टं यदि चैतन्यं तस्य आश्रयत्वं मनसि निधाय ग्रन्थिशब्दः प्रयुक्तः। ग्रन्थिस्थम् अविक्रिये साक्षिणि चिन्मात्रात्मनि कथमेव सम्भवति? इदं विकारः विकारिणि भवति, साक्षिणि चिन्मात्रात्मनि शुद्धचैतन्ये विकार अनास्पदे कथमेव भवति इति अत्र उक्तमस्ति। तत्र साक्षिणी इति शब्दः प्रयुक्तः। को नाम साक्षी? लोके अन्ये जनाः कार्यं कुर्वन्ति, यः कार्यम् अकुर्वाणः पश्यन्नेव अस्ति तस्य साक्षी इति लोके व्यवहारः। लोके व्यवहारः एवञ्च इदं शुद्धं चैतन्यं कमपि विकारं न प्राप्नोति। साक्षाद्द्रष्टे संज्ञायाम् इति सूत्रमस्ति, पाणिनिसूत्रम्। साक्षी चेता केवलो निर्गुणश्च इत्यपि श्रुतिरस्ति। तादृशस्थले साक्षिशब्दः प्रयुक्तः साक्षात्कार आश्रयः इत्यर्थे। साक्षाद्द्रष्टरि संज्ञायाम् इति पाणिनिसूत्रम्। अनन्तरं साक्षी चेता केवलो निर्गुणश्च इति श्रुतिः। तत्सर्वं यदि चिन्त्यते तर्हि साक्षात् कर्तृत्वेन साक्षित्वं तत् कथं ब्रह्मणि भवति इति पुनः शङ्का। तत्र अद्वैतिनः वदन्ति साक्षिशब्दस्य अर्थवर्णनं न कर्तव्यम्। अविद्याविषयकः अनुभवः एव साक्षी उच्यते। अग्रे आगमिष्यति सप्तविधानोत्पत्तिप्रकरणे इतोपि स्पष्टतया। साक्षिणी इत्यनेन अविद्याविषयक अनुभवरूपः अयं चिन्मात्रस्वरूपः भवति। तत्र कथम् इदं सम्भवति इति इदमेव उपपादयति। कर्तृत्वादिकं न आत्मधर्मः दृश्यधीनसिद्धित्वात्। दृशि अधीनसिद्धित्वं नाम ज्ञानाधीनसिद्धित्वम्, अनुभवाधीनसिद्धित्वम्, अनुभाव्यत्वम्। अयं विषयः पूर्वे उक्तः। रूपादेः अनुभाव्यत्वात् यथा आत्मधर्मत्वं नास्ति, तद्वत् तत्र उत्पत्त्यादयः अपि आत्मधर्माः न भवन्ति इति पूर्वमुक्तम्। इदानीं कर्तृत्वमपि नात्मधर्मः दृश्यधीनसिद्धित्वात् इति।
अद्वैतदृशी शब्दः प्रयुज्यते दर्शनार्थेन चैतन्यरूपार्थे। सुषुप्तिमूर्च्छाद् अहं प्रत्यय अपायेति आत्मानुभव दर्शनेन नात्मनः अहं प्रत्यय गोचरत्वम्। तत्र कश्चित् प्रश्नः क्रियते, अहम् इति प्रत्ययः भवति, अहम् इति प्रत्ययः भवति। एतादृशप्रत्ययैः किं भवति, अहमर्थस्य कर्तृत्वं लभ्यते। अहं जानामि, इत्यादिना अहमर्थस्य ज्ञातृत्वं प्रत्यक्षसिद्धम्। जानामि इत्यस्य ज्ञाता इत्यर्थः। ज्ञातृत्वेन उल्लिखितः अयं पुरुषः कर्तृत्वेन उच्यते। अहमेवाहं मां जुहोमि इत्यस्ति किल उपनिषदि। अहमेव अहं मां जुहोमि इति अहमर्थस्यैव जुहोमि इति कर्तृत्वम्। अहं जानामि इत्यत्र अहमर्थस्य ज्ञातृत्वम् उच्यते। एवञ्च ज्ञातृत्वसमानाधिकरणं कर्तृत्वम् अहमर्थे ज्ञातम्। पश्यतु, अहं त्वं ज्ञातृत्वं कर्तृत्वं एते समानाधिकरणधर्माः। एते समानाधिकरणाः धर्माः आत्मधर्माः किल। प्रत्यक्षेण आत्मत्वम् अहमर्थस्य ज्ञायते। प्रत्यक्षानुगुणश्रुत्या अहमर्थस्यैव ज्ञातृत्वम्, अहमर्थस्यैव कर्तृत्वम्, अहमर्थस्यैव आत्मत्वं ज्ञायते। भवता किम् उक्तम्? कर्तृत्वम् आत्मधर्मः, ज्ञातृत्वम् आत्मधर्मः, आत्मा भवति अनुभूतिः। परन्तु अत्र किं भवति, अहंत्वेन प्रतीयमाने पदार्थे कर्तृत्वं ज्ञातृत्वं च भासते। तर्हि आत्मा अहमर्थः एव भवति इति प्रश्नः। आत्मा अहमर्थे भवतु इति। पूर्वं किमुक्तम्, आत्मनः ज्ञातृत्वं नास्ति इति कथनकाले तत्र किमुक्तम्, अजडत्वाच्च अनात्मत्वं व्याप्तं जडत्वं संविधि व्यावर्तमानम् अनात्मत्वपि संविदः व्यावर्तयति। सा युक्तिः इदानीं न परामृश्यते। अजडत्वात् अनात्मा, अनात्मत्वात् जडत्वं, जडत्वाभावात् आत्मत्वं भवति संविधि। अहंकारस्य तु अनात्मत्वमेव। जडभिन्नस्य जडत्वं यदि अनात्मत्वं व्यापकं तर्हि जडभिन्नस्य आत्मत्वं भवति। व्यापकभूतजडत्वे सति अनात्मत्वमपि भविष्यति अहंकारे। व्यापकभूते जडत्वे सति आत्मत्वं तद्विरुद्धं, तद्व्याप्यविरुद्धं आत्मत्वं भवतु इति कथं प्रष्टुं शक्यते इति पूर्वमुक्तम्। कुत्र प्रष्टुं शक्यते? तत्र अहंकारे कथं वक्तुं शक्यते इति।
अत्र वदति अत्र प्रश्नः क्रियते कर्तृत्वं नात्वधर्मः ज्ञातृत्वं नात्वधर्मः इत्युच्यते। कर्तृत्वं कुतो नात्वधर्मः दृश्यधीन सिद्धित्वात् तथैव ज्ञातृत्वमपि नात्वधर्मः दृश्यधीन सिद्धित्वात् इत्युक्तम्। परन्तु प्रत्यक्षं कथमस्ति? ज्ञातृत्वं कर्तृत्वं च अहमर्थे एव अस्ति, वस्तुतः अस्ति इत्यस्ति। यत्र ज्ञातृत्वं वस्तुतः अस्ति इति प्रत्यक्षेण ज्ञायते, शुद्ध आनुगुण्यमपि वर्तते अथवा प्रत्यक्ष आनुगुण्यं श्रुतौ वर्तते, तत्र अस्माभिः किमर्थम् अवास्तविकत्वं वक्तव्यम्? अयम् आशयः। आत्मभिन्ने ज्ञातृत्वं कर्तृत्वं च वर्तते इति भवता उच्यते। मया तु किमुच्यते, आत्मन्येव कर्तृत्वं ज्ञातृत्वं च प्रत्यक्षसहितश्रुत्या ज्ञायते। तर्हि आत्मन्येव स्वीक्रियते। पुनः प्रश्नः भवति, अहमर्थे स्वीकरोमि, अहमर्थः आत्मा इति कथम् इति प्रश्नः। यदि अहमर्थे वस्तुतः ज्ञातृत्वं कर्तृत्वं च भवति तर्हि अहमर्थस्य आत्मत्वमपि भवतु इति प्रष्टुः अभिप्रायः। तत्र वदति सुषुप्तिमूर्च्छादौ अहं प्रत्ययापायेपि आत्मानुभवदर्शनेन आत्मनाहं प्रत्ययगोचरत्वम् अहं प्रत्ययगोचरत्वम् आत्मनः वक्तुं न शक्यते। अतः सुषुप्तिमूर्च्छादौ चतस्रः अवस्थाः भवन्ति, जाग्रत् स्वप्न सुषुप्ति मूर्च्छा इति चतस्रः अवस्थाः भवन्ति। जाग्रद्दशायां स्वप्नदशायां च अहङ्कारः अनुवर्तते, सुषुप्तिदशायां मूर्च्छादशायां च अहङ्कारविलयः भवति, अन्तःकरणस्य विलयः भवति अद्वैतसिद्धान्ते। अहं प्रत्ययः तदानीं नास्ति। सुषुप्तिकाले कोऽपि जनः अहम् इति अनुभवति वा? योगाचार्याः एव ब्रूयुः अहमपि आलये विज्ञानधारा निराभावैव इति, परन्तु अहं प्रत्ययः सुषुप्तिकाले नास्ति। मूर्च्छाकाले नास्ति। मूर्च्छा नाम का ज्ञायते वा? मरणाय अर्थसम्पत्तिः इति भगवान् आह। मरणाय अर्थसम्पत्तिः स्वयं सूत्रकारेण यथा उक्तं, बुद्धे अर्थसम्पत्तिः परिशेषादिति। मरणाय अर्थसम्पत्तिः प्रायः मरणमेव मूर्च्छा। मूर्छितः पुनः उत्तिष्ठति इति न निर्बन्धः। अतः मूर्च्छा मरणाय अर्थसम्पत्तिः। अस्तु, सुषुप्तिकाले एव अहं प्रत्ययः नास्ति चेत् मूर्च्छाकाले अहं प्रत्ययः अस्ति कथं वयं वदामः? ज्ञातं वा? नास्ति। अहं प्रत्ययः नास्ति चेत् आत्मानुभवः वर्तते, आत्मानुभवदर्शनेन इत्युक्तम्। तत्र कस्य प्रश्नः, आत्मानुभवः केतद्दृष्टः? आत्मानुभवदर्शनेन इत्यस्ति किल, केनापि तदानीम् आत्मानुभवः अस्ति इति ज्ञातं वा चेत् स्वयं प्रकाशत्वम् आत्मनः शुद्धित्वं, शुद्धित्वस्वयं प्रकाशत्वं नित्यमपि उक्तम्। श्रुतौ जानात्येव अयं पुरुषः सा श्रुतिः मास्तु, अन्या श्रुतिः वर्तते। स्वयं प्रकाशत्वश्रुतिः बहुश्रुतिः वर्तते। स्वयं प्रकाशत्वं यतश्रुतिसिद्धम्, अतः आत्मानुभवः तत्र दर्शनेन, आत्मानुभवस्य दर्शनेन आत्मानुभवः अस्ति इति प्रमाणप्रतिपन्नम् इत्यर्थः। कर्तृत्वे अहं प्रत्ययगोचरत्वे च अयमाशयः आत्मानुभवदर्शनेन इत्युक्तौ आत्मानुभवः अस्ति चेत् केनापि तत्र अनुभूतं वा इति प्रश्नः भवति।
तत्र अद्वैतिनः एवं ब्रूयुः आत्मानुभवः अस्ति, परन्तु अन्तःकरणसम्बन्धाभावात् न उल्लिख्यते अहं जानामि, परन्तु सः अनुभवः अस्ति, काले अस्ति, साक्षिरूपः इति च अयम् अनुभवः साक्षिरूपः काले वर्तते। कर्तृत्वे अहं प्रत्यये गोचरत्वे च आत्मना अभ्युपगम्यमाने देहस्यैव जडत्व परात्व अनात्मत्वादिप्रसङ्गो दुष्प्रयः। कर्तृत्वम् अहं प्रत्यये गोचरत्वं च आत्मना यदि स्वीक्रियते तदा देहस्य इव जडत्व परात्व अनात्मत्वादिप्रसङ्गः दुष्परिहारः। देहस्य इव जडत्व परात्व अनात्मत्वादिप्रसङ्गः भविष्यति। कथं चेत् आत्मा यदि कर्ता तदा अनुभाव्यधर्मवत्वात् जडस्य यथा देहः अनुभाव्यधर्मवान् जडो भवति, अनुभाव्यधर्मवान् देहः परात् भवति। परात् शब्दः अस्मद्रीत्या व्याख्येयश्चेत् एकः अर्थः, तेषां रीत्या व्याख्येयश्चेत् अपरः अर्थः। प्रत्यक् इति कश्चित् शब्दः, तस्य विपरीतः शब्दः पराक् इति। पराक्त्वं नाम इदं त्वं, पराक्त्वं नाम आत्मभिन्नत्वम् इति स्वीकुर्वन्तु, अत्यन्तं सुलभम्। स्वस्मै भासमानत्वं प्रत्यक्त्वम्। इदं पूर्वं श्रुतं वा? प्रत्यक्त्वं नाम किमिति श्रुतं वा? श्रुतं वा न वा? कुत्र अस्ति? कुत्रापि ग्रन्थः प्रत्यक् स्वस्मै भासमानत्वम् इति शब्दः वर्तते किल। स्वस्मै भासमानत्वं तस्य अर्थः ज्ञातो वा? यथार्थः अर्थः, वास्तविकार्थः ज्ञातो वा न वा उच्यताम्? स्वनिष्ठज्ञानार्थं स्वस्मै भासमानत्वं नाम स्वस्य ज्ञानार्थं तथा स्वस्मै भासमानत्वं नाम पश्यतु, ज्ञानमस्ति। ज्ञानं किं करोति? प्रकाशते। प्रकाशमानत्वं ज्ञानस्य स्वभावः। ज्ञानमर्थ प्रकाशः। ज्ञानस्य स्वभावः प्रकाशः। अयं प्रकाशः यस्मै भवति सः प्रत्यक्। मम ज्ञानम् आत्मने प्रकाशते। एतदपेक्षया सुलभतया वक्तव्यं चेत् अस्मदाचार्यरूपे स्वयं प्रकाशत्वफलित्वम् इति। स्वयं प्रकाशत्वफलित्वम् इति। इदं ज्ञानं स्वयं प्रकाशं वर्तते। स्वयं प्रकाशत्वप्रयुक्तं फलं कस्य भवति? स्वयं प्रकाशत्वप्रयुक्तं फलं कस्य भवति? ज्ञानस्य भवति वा? आत्मनो भवति। अतः आत्मा प्रत्यक्। आत्मा स्वयं प्रकाशः किल अस्माकं मते। आत्मनः स्वयं प्रकाशत्वस्य फलितः आत्मैव। इदमेव प्रत्यक्। इतोपि वदामि वा? प्रत्यक्त्वं नाम स्वकर्तृक व्यवहार प्रयोजक धर्मवत्। आत्मा व्यवहारं करोति। आत्मा किल व्यवहर्ता। शरीरद्वारा वा वागादीन्द्रियद्वारा वा आत्मा ही व्यवहर्ता। स्वकर्तृक व्यवहार प्रयोजक धर्मः
कस्य भवति आत्मनः एव भवति। एवं रीत्या बहु परिष्काराः तत्र सन्ति। आचार्योक्तरीत्या स्वयं प्रकाशत्वं फलितं ज्ञानस्य वा आत्मनो वा आत्मापि ज्ञानस्वरूपः अस्माभिः चिन्तयन्ते आत्मनो वा ज्ञानस्य वा स्वयं प्रकाशत्वस्य यत् फलं भवति तत् फलभागः प्रत्यक् परात् इत्युक्तौ धर्मभूतज्ञानं परागेव इदमा निर्दिश्यते धर्मभूतज्ञानं मम ज्ञानं जातमिति वदति मम ज्ञानं जातमिति व्यतिरेकेण निर्दिशति ज्ञानं घटपटादयः पराक् पदार्थः एतावत् ज्ञातव्यम् इदानीं परस्मै भासमानत्वं पराक्त्वम् इत्युच्यते। एतद्विषये आचार्याणां मध्ये किञ्चित् परिष्कारे क्लेशः वर्तते। केचित् आचार्याः अन्यथा परिष्कारं कृतवन्तः। सः परिष्कारः तत्र इदानीम् अस्माभिः उक्तः किल तद्रीत्या योजनीयः इति न्यायसिद्धान्तेन व्यक्तमस्ति। अस्तु पश्यामः। इदमेव पराक्त्वम् अत्र विवक्षितम्। अद्वैतमते पराक्त्वं नाम व्यापकत्वम् तद्भिन्नत्वं चैतन्यभिन्ने चैतन्यं हि प्रत्यक् व्यापकम् इति उच्यते। स्वस्मै भासमानत्वमिति परिष्कारः तेषां मते नास्ति एव। एवम् अनात्मत्वादिप्रसङ्गो दुष्परिहारः। अहं प्रत्यये गोचरात् कर्तृतया प्रसिद्धा देहात् तत्क्रिया फल स्वर्गादेः भोक्तु आत्मनः अन्यत्वं प्रामाणिकानां प्रसिद्धमेव। अहं प्रत्यये गोचरात् कर्तृतया प्रसिद्धा देहात् लोके देहः अहं प्रत्यये गोचरः वर्तते। अहं स्थूलः अहं कृशः। वेदेपि क्रियाः देहाश्रयाः दृष्टाः। विष्णुक्रमान् क्रमते विष्णुक्रमान् क्रमते इति श्रुतिः वदति। तद् विष्णुक्रमान् क्रमते नाम कश्चित् क्रमविशेषः तत्र मृत्युजा कर्तव्यम् यजमानेन कर्तव्यम्। विष्णुक्रमणं यदस्ति तत् केन क्रियते देहेन क्रियते। वैधक्रियाः लौकिकक्रियाश्च देहनिष्ठाः भवन्ति। तदेव उच्यते अहं प्रत्यये गोचरात् कर्तृतया प्रसिद्धात् देहात्। देहात् आत्मनः षष्ठन्तशब्दः तत्क्रियाफलस्वर्गादे भोक्तुः आत्मनः भिन्नत्वम् अन्यत्वं प्रामाणिकानां प्रसिद्धमेव। प्रसिद्धमेव इति किमर्थम् उच्यते चेत् आत्मा देहात् भिन्नः इत्यत्र वैशेषिकाणामपि अभिमतिः वर्तते। मयैव उच्यते इति न मन्तव्यं, सर्वेषामपि इष्टम्। तथैव अहमर्थात् ज्ञातुरपि आत्मा विलक्षणः। दृष्टान्तीकरोति देहात् यथा वा आत्मा भिन्नः तथैव ज्ञातुरपि आत्मा भिन्नः। अयमंशः वैशेषिकेण न स्वीक्रियते। तथा अहमर्थात् ज्ञातुरपि विलक्षणः साक्षी प्रत्यगात्मा इति प्रतिपत्तव्यम्। तत्र पक्षद्वयम् उक्तं। पूर्वम् अहं प्रत्यये गोचरत्वं देहे उक्तं। ततः परं तदा अहमर्थात् ज्ञातुः अपि इति उक्तम्। अन्यस्य पक्षो अहमर्थगोचरत्वं ज्ञातरि अस्ति इति अतस्तात् अप्रमाणिक अहं प्रत्ययगोचरत्वेन इत्युक्तं सुप्रकाशः। अतः उभयत्र देहेपि भ्रमः कर्ता इति दृष्टान्तदाष्टान्तिकं भवति। पक्षद्वयं नोक्तम्। अहं प्रत्ययगोचरः
देहः यथा वा आत्मनो भिन्नः इति सर्व सम्मतं तथैव अहं प्रत्ययगोचरः ज्ञाता अपि आत्मभिन्नः पक्षद्वयं नास्ति। अहं प्रत्ययगोचरत्व अविशेषे अहं प्रत्ययगोचरः देहः आत्मभिन्नः इत्यत्र सर्वेषां प्रतिपत्तिः विप्रतिपत्तिर्नास्ति। तद्वत् अहं प्रत्ययगोचरत्वाश्रयः अयं ज्ञातापि आत्मभिन्नः इति कथने तात्पर्यं पक्षद्वयं नास्ति। एवम् अविक्रय अनुभवस्वरूपस्यैव अभिव्यञ्जकः जडोऽपि अहङ्कारः स्वाश्रयतया तम् अभिव्यनक्ति इति। किन्तु अन्यः विषयः अहङ्कारः वर्तते किल, अहङ्कारः अविक्रय अनुभवस्वरूपस्य अभिव्यञ्जकः। अविक्रय अनुभवः चैतन्यम्, अविक्रय अनुभवः चैतन्यं, तस्य अनुभव अभिव्यञ्जकः भवति अहङ्कारः। अयम् आशयः अविक्रय अनुभवस्वरूपस्य अभिव्यञ्जकः यतः अहङ्कारः ततः जडोऽपि स्वाश्रयतया अभिव्यनक्ति इति अन्वयः वक्तव्यः। अयम् अनुभवः अविक्रयस्वरूपः। विकारस्तावत् अन्येषां किल, चैतन्यस्य को विकारः, अविक्रय अनुभवस्वरूपः। अविक्रय अनुभवस्वरूपः कः? अहङ्कारः। अविक्रय अनुभवस्वरूपः भवति अहङ्कारः, आत्मा। सः आत्मा केन अभिव्यज्यते? अहङ्कारेण अभिव्यज्यते। किमर्थम् उच्यते? इदं शुद्धचैतन्यम् अभिव्यञ्जयितुं समर्थः अहङ्कारः यद्यपि जडः तथापि स्वाश्रयतया अभिव्यङ्ग्यम् अभिव्यञ्जयति। ज्ञातवान् अत्र घटः वर्तते, घटः चैतन्यम् अभिव्यञ्जयति वा? तदर्थम् इदं वाक्यं वर्तते। जडः अहङ्कारः स्वाश्रयतया अनुभवम् अभिव्यनक्ति इति कुतः नोक्तम्? चेत् जडः इत्युक्तौ घटोऽपि जडः, घटः चैतन्यम् अभिव्यञ्जयति वा? न अभिव्यञ्जयति। अहङ्कारः एव अभिव्यञ्जयति, अतः जडोऽपि इत्युक्तम्। अतः अविक्रय अनुभवस्वरूपस्य अभिव्यञ्जकः इति विशेषणं दत्तम्। एतद्विशेषणदानेन अपिशब्दार्थः फलितः, अन्यथा अपिशब्दः अनावश्यकः। व्यञ्जकत्वादेव व्यञ्जकत्वाख्यविशेषणविशिष्टत्वात् तत्र वैलक्षण्यं जडविशेषे अहङ्कारे लब्धम्। पङ्क्त्यर्थः ज्ञायते वा? जडोऽपि अभिशब्देन वैलक्षण्यम् उच्यते, इतरजडवैलक्षण्यम् उच्यते। तद्वैलक्षण्यं सूचितमेव भाष्यकृता। अविक्रय अनुभवस्वरूपस्यैव एवकारः। एवकारः किमर्थमिति चेत् अस्यैव अभिव्यञ्जकः एव, अन्यस्य अभिव्यञ्जकः न भवति। अहङ्कारः अन्यस्योपि न अभिव्यञ्जयति, इदमेव अभिव्यञ्जयति। स्वाश्रयेण स्वनिष्ठतया बहुव्रीहिसमासः। स्वम् आश्रयः यस्य सः स्वाश्रयः तस्य भावः स्वाश्रयतात्, स्वाश्रयतया स्ववृत्तितया स्वनिष्ठतया। अभिन्नत्वेनैव ज्ञानं भवति किल? अभिन्नत्वेन तथा नास्ति। कुत्र अभिन्नत्वेन ज्ञानं भवति? जानामि इति किल भवति। अहं जानामि, अभिन्नत्वम्। अहं
ज्ञानाश्रयः इति किल तस्य अर्थः। भवान् जानाति इत्यस्य कोऽर्थः? भवान् ज्ञानमित्यर्थो वा किल? भवान् जानाति इत्यस्य भवान् ज्ञानाश्रयः इत्यर्थः। अयम् अहमर्थः ज्ञानं स्ववृत्तित्वेन अभिव्यञ्जयति किल? अहं ज्ञानमिति कस्यापि प्रयोगः नास्ति किल, अहं जानामि इति किल लोके प्रयोगः दृश्यते इति तदेव प्रतिपादयति। आत्मस्थतया अभिव्यङ्ग्य अभिव्यञ्जनम् अभिव्यञ्जकानां स्वभावः। तत्र आत्मस्थतया आत्मसनिष्ठतया अभिव्यञ्जनम् अभिव्यञ्जकानां स्वभावः इति तस्य प्रश्नः। अभिव्यञ्जकः सर्वोऽपि सनिष्ठत्वेन अभिव्यञ्जयति वा इति कश्चित् प्रश्नः। प्रदीपः सनिष्ठत्वेन घटम् अभिव्यञ्जयति वा इति चेत् प्रभा किल अभिव्यञ्जयति न प्रदीपः। प्रभा हि स्वसंयुक्ततैव घटपटादिकम् अभिव्यञ्जयति। स्वयं अत्र भाष्यकारः तेषां मतमनुदति। पश्यन्तु, दर्पणजलखण्डादिः दर्पणः स्वनिष्ठतया मुखम् अभिव्यञ्जयति। दर्पणे मुखमिति प्रतीतिः। जलं स्ववृत्तितया बिम्बं चन्द्रबिम्बम् अभिव्यञ्जयति। खण्डः खण्डो नाम कः? खण्डो मुण्डपूर्णशृङ्गो गौः इति। खण्डो नाम गोविशेषः, खण्डो नाम व्यक्तिविशेषः। यस्य शृङ्गं खण्डितं वर्तते सः गौः खण्डो गौः। सर्वथा शृङ्गं नास्ति चेत् मुण्डो गौः, पूर्णशृङ्गो गौः स्पष्टः। तत्र खण्डगो व्यक्तिः दृष्टा अनेन। तया व्यक्त्या गोत्वम् अभिव्यज्यते। स्वनिष्ठत्वेन किल गोत्वम् अभिव्यक्ति। तत्कृतोऽयं जानाम्यहमिति भ्रमः इति उक्तमस्ति। अत्र स्वभावशब्दः उक्तः। स्वभावो दुरतिक्रमः इति अभिप्रायेण इत्युक्तौ तत्त्वटीकायां स्वभावो दुरतिक्रमः इति शब्दः प्राचीनशब्दः रामायणे विषयः कदाचित्, परन्तु कुसुमाञ्जलौ तु वर्तते। रामायणे बहु प्राचीनशब्दः सः स्वभावो दुरतिक्रमः इति। एवं जातं। ततः च भवन्तः इदम् अवश्यम् अवगच्छन्तु। किमिति? क्रमेण अद्वैतिनः स्वमतस्य पोषणं कुर्वन्ति। येन क्रमेण पोषणं कुर्वन्ति तेन क्रमेण खण्डनं भविष्यति। अतः इयं धारा यदि यथावत् न बुद्धौ तिष्ठति तथा खण्डनग्रन्थे कीदृशेव क्लेशः भवेत्। तत्र वदति भो अनुभूति स्वप्रकाशः। इदमेव खण्डनम् आनन्दश्रीचरणैः क्रियते। अनुभूति स्वप्रकाशः। स्वप्रकाश अनुभूतिः स्वाभिव्यङ्ग्येन जडेन अहङ्कारेण अभिव्यज्यते इति कथं वक्तुं शक्यते? प्रदीपेन घटः अभिव्यज्यते इति। प्रदीपेन घटः अभिव्यज्यते इत्यत्र पश्यन्तु, प्रदीपेन अभिव्यङ्ग्यः घटः तेन घटेन प्रदीपः अभिव्यज्यते इत्युक्तौ कोऽपि स्वीकरोति वा इति चेत् सः वदति दृष्टान्तः वर्तते। पश्यन्तु, रविकरनिकराभिव्यङ्ग्य करतलस्य तदभिव्यञ्जकत्व दर्शनात् इति। अयमाशयः इयम् अनुभूतिः प्रकाशयति अभिव्यञ्जयति अहङ्कारः। तथा स्वीकर्तव्यम्। अद्वैतिनां सिद्धान्ते सर्वेपि पदार्थाः ब्रह्मणा साक्षिणा अभिव्यङ्ग्याः
साक्षिभास्यत्वं नास्ति चेत् पदार्थानां स्थितिरेव न भवति। असत्यपदार्थानां ज्ञानाधीनसत्ता अपेक्षिता किल। यथा रजतं सुक्तिरजतं तत्र अनिर्वचनीयं ज्ञानकाले एव भवति। तथैव व्यावहारिकपदार्थाः सर्वेपि साक्षिभास्याः। साक्षिभास्यत्वं नास्ति एते पदार्थानां सत्यैव न भवति। अस्तु, अहङ्कारस्य अनुभूतिप्रकाश्यत्वमस्ति। तेन अहङ्कारेण अनुभूतिः प्रकाश्यते इत्युक्तौ विरोधः किल इति चेत् तत्र उदाहरणम् उच्यते। इदमेव अद्वैतिनां वैशिष्ट्यं। सर्वत्रापि उदाहरणतैः आनीयते। अत्र रविकर निकर अभिव्यङ्ग्य रविकर निकराभिव्यङ्ग्य करतलस्य तद् अभिव्यञ्जकत्वदर्शनात्। रविकरः नाम किरणाः। रविकर निकर अभिव्यङ्ग्यस्य निकरो नाम समुदायः। रविकर निकराभिव्यङ्ग्यस्य अभिव्यङ्ग्यः भवति अभिव्यङ्ग्यं करतलम्। इदं करतलं रविकरनिकरेण अभिव्यङ्ग्यम्। अत्र रविः अस्माभिः दृश्यते, रविकिरणाः अस्माभिः दृश्यन्ते। रात्रौ एवं हस्तः स्थाप्यते चेत् किरणाः अभिव्यञ्जन्ते वा? एवञ्च स्वाभिव्यङ्ग्येन अभिव्यञ्जनं भवितुमर्हति। तद्दृष्टान्तः वर्तते। जालकरं निष्क्रान्तद्युमणिकिरणानां तदभिव्यङ्ग्येनापि करतलेन स्फुटतरप्रकाशो हि दृष्टचरः इति। द्युमणिर्नाम सूर्यः। जालकरन्ध्र निष्क्रान्तद्युमणिकिरणानां तदभिव्यङ्ग्येनापि करतलेन स्फुटतरप्रकाशो हि दृष्टचरः इति। अत्र स्वयं प्रकाशत्वस्य विरोधः भवति। अनुभूतिस्वप्रकाशः इत्युक्तौ अस्माभिः इदानीं पराभिव्यङ्ग्यत्वं स्वीक्रियते चेत् अनन्याधीनप्रकाशत्वरूप स्वयं प्रकाशत्वस्य विरोधः भवति किल। समाधानं ज्ञायते वा? सजातीय अपेक्षा नियमरहिता इत्येव उक्तमस्ति। अहङ्कारस्तु न सजातीयः। अहङ्कारस्तु न सजातीयः। अनुभूत्यन्तरं निरपेक्षतया उक्ता वर्तते। दृष्टान्तिको वेदः दृष्टान्तिको भेदः कुत्र नास्ति। द्विवारं सम्यक् प्रतिपादयति। जालकरन्ध्र निष्क्रान्तद्युमणिकिरणानां तदभिव्यङ्ग्येनापि इत्यनेन अतिशब्देन वैशिष्ट्यमुच्यते। तदभिव्यङ्ग्यत्वे सत्यपि करतलं प्रकाशयत्येव। स्फुटतरप्रकाशो हि दृष्टिकर अनुभवं प्रमाणयति। असिद्धिर्वक्तुं न शक्यते इति। यो दृष्टान्तः प्रोक्तः स दृष्टान्तः असिद्धः इति न वक्तव्यं। तत्र प्रमाणं प्रदर्शयति अनुभवम्। सजातीयनिरपेक्षत्वमेव उक्तं। तथा सति सजातीयत्वमपि नास्ति इत्यपि भासते। इत्युक्ते सजातीय अनुभूतिरपि नास्ति इत्यपि भासते। नानात्वमपि न भासते। नास्ति इत्युक्तौ अनुभूत्यन्तरं नास्ति इत्युक्तं। परन्तु अत्र यतः तत्र सजातीयत्वं न उक्तं तदेव हेतोः अहङ्कारस्य अभिव्यञ्जकत्वं अत्र विरोधत्वेन वक्तुं शक्यते इति उक्तं किल। सति विजातीयवस्तु अस्ति इति व्यावहारिकपदार्थः किल। तत्र अयम् अनुमानप्रयोगः सर्वमपि व्यावहारिकदशायां किल। व्यावहारिकदशायाम् उच्यते। भोः अनुमानप्रयोगः क्रियते। बहवः इदानीं बहूनि उदाहरणानि उच्यन्ते। तावद्दूरं भवति किमर्थं उच्यते। अहङ्कारेण अभिव्यक्तिः उच्यते किल। अहङ्कार इति द्वितीयपदार्थः स्वीक्रियते वा इति द्रष्टुं शक्यते। एतत् सर्वं व्यावहारिकम्। स्वयं प्रकाशत्वपरिष्कारः यः वर्तते तत् सजातीय अपेक्षा नियमरहितः इत्यम् उक्तं। तावदेव
एतत् सर्वं तु व्यावहारिकं तैः उच्यते। व्यावहारिकं किञ्चित् विजातीयं भवतु, परन्तु व्यावहारिकं सजातीयमपि नास्ति। एवमेव स्वारस्यं, व्यावहारिकं सजातीयमपि नास्ति। अनुभूतिविषये यतः अहं जानामि इति ज्ञाता अयम् अहमर्थः चिन्मात्र आत्मनः पारमार्थिको धर्मः अतएव सुषुप्तिमुक्त्योः नान्वेति। अहं जानामि इत्यत्र ज्ञाता अयम् अहमर्थः, सः चिन्मात्र आत्मनः पारमार्थिको धर्मः नास्ति। इदानीम् अहमर्थः वर्तते, अहमर्थः धर्मः इति वदति। ब्रह्म व्यतिरिक्तं सर्वं ब्रह्मणि अध्यस्तम्। अहङ्कारोऽपि ब्रह्मणि अध्यस्तः एव, परन्तु पारमार्थिकः नास्ति। पारमार्थिकः धर्मः अयं नास्ति। अतः किं भवति? सुषुप्तिमुक्त्योः नान्वेति। सुषुप्तिकाले अहङ्कारः न भवति, मुक्तिकाले अपि नाम न भवति। अत्र किञ्चित् वक्तव्यम्। अपारमार्थिकः धर्मः इति कथनेन सुषुप्तिमुक्त्योः अनुगतत्वाभावः कथम् उच्यते? सुषुप्तिमुक्त्योः अनुगतत्वाभावं प्रति, अनुवृत्त्यभावं प्रति पारमार्थिकत्वाभावः कथं प्रयोजकः? पारमार्थिकः धर्मश्चेत् अनुवर्तते सुषुप्तिमुक्त्योः, अपारमार्थिकः धर्मश्चेत् नानुवर्तते इत्यत्र किं नियामकं? किमर्थमिदम् उक्तम् इति चेत् अत्र तत्पटीकायाम् एवम् उच्यते, पूर्वम् अहं बुद्धे सुषुप्त्यादौ अभावात् सिद्धान्तिसम्मतस्वरूपधीत्वयोगेन धीत्वयोगेन अन्यगोचरत्वम् उक्तम् इति पंक्तिरस्ति। एवं धीत्व अयोगेन इति तत्र परिष्करणं कृतं वर्तते। पूर्वम् अहं बुद्धेः, पूर्वं ग्रन्थे किम् उक्तम्? अहं बुद्धिः सुषुप्त्यादौ नास्ति। अतः सिद्धान्तिसम्मत स्वरूपधीत्वं तत्र नास्ति। सिद्धान्ति सम्मतं धीत्वं नास्ति इति कृत्वा, नाम सिद्धान्ति सम्मतं ज्ञानस्वरूपत्वं, सिद्धान्ति नाम वेदान्ति, तत्सम्मतं यत् धीत्वं ज्ञानस्वरूपत्वम् आत्मनः तत् नास्ति इति कृत्वा अहमर्थस्य अन्यगोचरत्वम् उक्तम्। अन्यगोचरत्वं नाम अहमर्थस्य दृश्यत्वम् उक्तम्, अनुभाव्यत्वम् उक्तम्। पूर्वम् अहमर्थस्य सिद्धान्तसम्मतज्ञानस्वरूपत्वं नास्ति। अतः अहमर्थः पराग् भवति, अन्यगोचरः भवति इत्युक्त्वा। अत्र किं वदति? प्रत्येतव्यात् अतिरेकः अहंत्वम् इति। प्रत्येतव्यात् अनतिरेकः इति कश्चित् परिष्कारः वर्तते, प्राचीनपरिष्कारः, नैयायिकानां परिष्कारः। प्रत्येतव्यात् यः भेदः, यः अभेदः, अनतिरेकः इति। प्रत्येतव्यात् अनतिरेकः अहंत्वम्।
कश्चित् प्रत्येति प्रत्येतव्यपदार्थः घटपटादि तस्मात् अनतिरिक्तत्वमेव अहंत्वम् इत्युच्यते। घटपटाद्यपेक्षया अहमर्थः अनतिरिक्तः इति किम् उच्यते चेत् यथा वा घटपटादयः प्रत्येतव्याः वर्तन्ते तद्वत् अहमर्थोऽपि ज्ञानविषयः भवति इत्यर्थः। तावदेव आत्मनः अपि कदाचित् प्रत्येतव्यात् अनतिरिक्तत्वमस्ति, कदाचित् आत्मा ज्ञायते एव इति कश्चित् वदति। आत्मनः अपि ज्ञानविषयत्वं भवितुमर्हति। अतः अहमर्थो नाम प्रत्येतव्यात् अनतिरिक्तः, सोऽपि प्रत्येतव्यः एव। तर्हि प्रत्येतव्यश्चेत् तत्र सुषुप्तिकाले अहमर्थः भवतु इति चेत् तत्र वदति व्यापकाभावे व्याप्यं न भवति। सुषुप्तिमुक्त्योः नाम यतः अहं जानामि इति ज्ञाता अहमर्थः चिन्मात्र आत्मना न पारमार्थिको धर्मः इति कथनेन किम् उक्तमस्ति, अस्य आत्मधर्मत्वं नास्ति चेत् तस्य अन्वयः अपि न भवति। सुषुप्तिकाले अहमर्थप्रकाशकाम् इति कथं वक्तुं शक्यते। सुषुप्तिकाले एवमेव तत्त्वटीकायाः अर्थः ज्ञातः वर्तते, अथवा तत्त्वटीकां त्यजामः, अत्र तत्त्वटीकायाः अर्थं त्यजामः। यथाश्रुतभाष्यस्य अर्थः एवं वर्तते, अहं जानामि इति ज्ञाता अहमर्थः चिन्मात्र आत्मनः, आत्मा तु चिन्मात्रस्वरूपः, तत्र तु अन्यपदार्थः पारमार्थिकः भवितुं नार्हति। यतः चिन्मात्रस्वरूपः आत्मा, तत्र पारमार्थिकः धर्मः अहमर्थः ज्ञाता अहमर्थः न भवितुम् अर्हति। पारमार्थिकधर्मः न भवति चेत् सुषुप्तिमुक्त्योः नान्वेति इत्युक्तम्। कुतः इति चेत् सुषुप्तिकाले मुक्तिकाले च शास्त्रं वदति अहं तत्र मनुष्यो वा व्याघ्रो वा इत्यादिकं न जानामि इति श्रुतिरेव वदति। ऐह व्याघ्रो वा सिंहो वा यद्वृको वा यद्यद्भवन्ति तदा भवन्ति इति श्रुतिः वर्तते। तत्र सा श्रुतिः अनन्तरं मया वर्ण्यते। तत्र सुषुप्तिकाले व्याघ्रादि अभिमानः नास्ति, परन्तु कदा व्याघ्रादि अभिमानः वर्तते? प्रातः जाग्रत्काले अभिमानः वर्तते, सुषुप्तिकाले तु नास्ति। कुतः नास्ति? एते अपारमार्थिकाः धर्माः मनुष्यत्वादयः, अहं मनुष्यः, अहं दीर्घः, ह्रस्वः, अहं श्वेतः, अहं श्यामः इत्यादि धर्माः तत्र नानुवर्तन्ते, सुषुप्तिकाले नानुवर्तन्ते। तथैव अपारमार्थिकः अयं धर्मः ज्ञाता इति अपारमार्थिकत्वादेव नानुवर्तते। इत्युक्ते तस्मिन् काले ये पदार्थाः अध्यासः भवन्ति तेषां सर्वे निवारणं भवति। अध्यस्थाः केऽपि न भवन्ति किल तत्र। सुषुप्तिकाले अध्यासः नास्ति, तस्य अविद्या अपि नास्ति इति भवति। अविद्या भवति, अध्यासः साक्षी भवति तावदेव। अविद्या भवति चेत् अध्यासः भवति इति न निर्बन्धः। अविद्या भवति, विक्षेपः नास्ति। विक्षेपो नाम तत्र इदानीं भवति अयं घटः, अयं पटः, भवान्, अहं, मया पाठ्यते, भवान् पठति, एतादृशभेदज्ञानं तु विक्षेपः। तादृशविक्षेपः तदानीं नास्ति, तावदेव। अविद्या कुत्र गच्छति?
इत्यादि भवति। तदेव उच्यते अपारमार्थिकाः धर्माः मनुष्यत्वादया यथा नानुवर्तन्ते तद्वत् अहमर्थोऽपि नानुवर्तते। तत्र अहमर्थोल्लेखविगमेन स्वाभाविक अनुभवमात्ररूपेण आत्मा अवभासते। तदेव निरूपयति कुतः अहमर्थो ज्ञातः तत्र नानुवर्तते इति चेत् अनुभवः नास्ति किल। अहम् अनुभवामि इति अहम् अर्थः तत्र नानुभूयते। अहमर्थ उल्लेखविगमेन स्वाभाविक अनुभवमात्ररूपेण आत्मा अवभासते। ज्ञातं वा? अतएव सुप्तोत्थितः कश्चित् मामप्यहं न ज्ञातवान् इति परामर्शः कदाचित्। सुप्तोत्थितः इति अस्ति किल। सुप्त इति शब्दः भावे भावे सुप्तिः इत्यर्थः। सुप्तेः उत्थितः इत्यर्थः। अथवा सुप्तश्चासौ उत्थितश्च इति वक्तुं शक्यते। सुप्तश्चासौ उत्थितश्च इत्युक्तौ सुप्तिविशिष्टश्च उत्थितः समान्तरम् उत्थितः इत्यर्थः। सः कदाचित् मामप्यहं न जानामि। अस्माकं द्रविडभाषायाम् उच्यते यन्ने वदतु निनन्। तत्र मामप्यहं न जानामि तेन किं भवति? अहमर्थः तत्र नासीत्। सुषुप्तिः एकस्य जीवस्य सुषुप्तिकाले सर्वे पदार्थाः एकस्य जीवस्य आं तर्हि एकमेव चैतन्यम् अंतःकरणानि विद्यन्ते किल। तत्र अवच्छिन्नचैतन्यस्य सुषुप्तिकालः नास्ति। भवतः अहङ्कारः तस्य अहङ्कारश्च परस्परं भिन्नौ। भवतः सुषुप्तिकाले भवदहङ्कारः नानुवर्तते। स तु जाग्रदवस्थायां वर्तते, तस्य अहङ्कारः तत्र वर्तते एव। अहङ्कार अन्तःकरणानि भिन्नानि। तस्मात् इदानीं तत्र समापनं क्रियते अद्वैतिनां सिद्धान्तस्य। तस्मात् परमार्थतः निरस्त समस्त भेद विकल्प निर्विशेष चिन्मात्रैकरस कूटस्थ नित्य संविदेव भ्रांत्या ज्ञातृ ज्ञेय ज्ञानरूप विविध विचित्र भेदा विभक्ततैः। तत्र परमार्थतः निरस्त समस्त भेद वस्तुतः निरस्त समस्त भेद सजातीय विजातीय स्वगत भेद। तस्मात् इत्यनेन किम् उक्तं? बहूनि श्रुति स्मृत्यादि प्रमाणानि उक्तानि। अनुग्राहकाणि बहूनि प्रमाणानि उक्तानि। तत्र किमुच्यते? निरस्त समस्त भेद विकल्पः। भेद विकल्पो नाम भेदे वैचित्र्यम्। निरस्त समस्त भेद विकल्प तादृश भेद विकल्पं यद् निर्विशेषं चिन्मात्रम्। तर्हि निरस्त समस्त भेद विकल्पम् इति कथनानन्तरं निर्विशेष इति भवति। स्वगतभेदं विहाय सर्वं तत्र खण्डितवान्। स्वगतभेद निरसनार्थं निर्विशेष इत्युक्तम्। चिन्मात्रैकरस शब्दः प्राग्वत् इति तत्र टीका। चिन्मात्रैकरस इत्यस्ति किल। तर्हि चिन्मात्रैकरस इति किमर्थं वक्तव्यम्? चिन्मात्रैकरस इत्यस्य चिन्मात्रमेव स्वभावः इति। प्राग्वद् इत्युक्तं प्राग्वद् नाम चिन्मात्रमेव तस्य एकः रसः इत्यर्थः।
प्राग्वती इत्येतेन उक्तं कुत्रापि व्याख्यातम् इति भाति महापूर्वपक्ष आरम्भे न व्याख्यातम्, अन्यत्र कुत्रापि व्याख्यातम् इति भाति। यतोहि व्याख्यातं चेदेव प्राग्वती इति वदन्ति। सिंहात्रैकरस कूटस्थं निर्विकारं नित्यसंविदेव भ्रान्त्या ज्ञातृज्ञेय ज्ञानरूप विविध विचित्र भेदा विवर्तते। ज्ञातृरूपः ज्ञेयरूपः ज्ञात्रवच्छिन्न ज्ञानरूपः ज्ञेयावच्छिन्न ज्ञानरूपः इति विविध विचित्र भेदाः वर्तन्ते। एते विवर्ताः वर्तन्ते, एते विवर्ताः वर्तन्ते, एतेषां विवर्ताः इति नाम। तादृश भेद विशिष्टा सती भेदा इति स्त्रीलिङ्गशब्दः। भेदा इयं संवित् भ्रान्त्या विवर्तते। भ्रान्त्या विवर्तते नाम भ्रान्त्या इति तृतीयायाः प्रकारत्वमर्थः। भ्रान्तिनिरूपित प्रकारिताश्रयः तत्र भ्रान्त्या विवर्तते इत्यस्य भ्रान्त्या इति तृतीयायाः विशेष्यत्वमर्थः इति वक्तुं न शक्यते। तत्र विशेषप्रकारत्वम् इति वक्तुं शक्यते। वदामि, भ्रान्त्या भ्रान्ति प्रकारक भ्रान्ति निरूपित प्रकारता अर्थः। भ्रान्ति निरूपित प्रकारता निरूपित विशेषताश्रयः भेदा संवित्। अथवा एवं कुर्मः, भ्रान्त्या इत्यस्य प्रयुक्तत्वमर्थः तृतीयायाः चेत् विवर्तः एव भ्रान्तिः, विवर्तः एव भ्रान्तिः। भ्रान्त्या विवर्तते इति कथनं तु अयुक्तम्। भ्रान्तिप्रयुक्त अभेदे प्रयुक्तत्वं भवति, अभेदे प्रयुक्तत्वं भवति। प्रथमतः एवम् अन्वयं वदामि, संवित् ज्ञातृज्ञेय ज्ञानरूप विविध विचित्र भेदा विवर्तते इत्यस्ति। विवर्तते इत्यत्र विवर्त शब्दस्य भ्रान्तिः अर्थः। ते इति आख्यातः वर्तते किल, आख्यातस्य विशेष्यत्वमर्थः। भ्रान्तिनिरूपित विशेष्यत्वाश्रयः संवित्, कूटस्थ नित्य संवित्। ज्ञातृ ज्ञेय ज्ञानरूप विविध विचित्र भेदा इत्यस्ति किल, तत्र भेदा तादृश भेद विशिष्टा संवित् भ्रान्ति विषयः, विवर्त विषयः, विवर्त विशेष्य, विवर्त विशेष्यम् इति वक्तव्यम्। परन्तु ज्ञातृ ज्ञेय ज्ञानरूप विविध विचित्र भेदत्व विशिष्ट इति उच्यते किल, तादृश भेदत्वेन रूपेण भेदत्वप्रकारक विवर्तविषयः इति कथं लभ्यते चेत् घटत्वविशिष्टः भासते, विवर्तते नाम भासते किल। भ्रान्तिरूपभासनं, भ्रान्तिनिरूपितं भासनं यदि भवति तदानीं विवर्तते इति वदामः। भ्रान्तिप्रमासाधारण्येन भासते इति प्रयोगं कुर्मः। भ्रान्तिप्रमासाधारण्येन भासते इति प्रयोगं कुर्मः। भ्रान्ति चेत् विवर्तते इति प्रयोगं कुर्मः। निष्कर्षः कर्तव्यः, विवर्तते इति शब्दः कस्मिन् अर्थे वर्तते। तर्हि घटत्वविशिष्टः भासते इत्यत्र घटत्वप्रकारता निरूपित भासन, घटत्वप्रकारता निरूपित भासनम् इत्यस्ति किल, भासनशब्दस्य विशेषता इत्यर्थः। तत्र भासनशब्दस्य विशेषता इत्यर्थः। घटत्वप्रकारता निरूपित विशेषताश्रयः अयम्, अयं घटः, अयं घटत्वविशिष्टो भासते इति कश्चित् वदति इति मन्यताम्। तर्हि शाब्दबोधः कथं भवति, इच्छा अस्ति चेत् वदामि। अयं
घटो भासते इति प्रयोगः। घटशब्दस्य घटत्वविशिष्टः अर्थः। घटत्वविशिष्टः भिन्नः अयं विषयताश्रयः इति शब्दबोधः। भासुधातोः विषयत्वमर्थः, विषयताश्रयः इति शब्दबोधः। परन्तु अस्माकं विवक्षितार्थः कः? घटत्वप्रकारक ज्ञानविषयः अयम् इति किल वक्तव्यं। वस्तुतः घटत्वाश्रयः भासते इति कथने तात्पर्यं नास्ति किल। तर्हि घटत्वप्रकारज्ञानविषयः इति कथं लभ्यते चेत् तत्र कश्चित् न्यायः वर्तते। अयं घटो भासते इत्यत्र भासुधातोः विषयत्वेव अर्थः भवतु। भासुधातोः विषयत्वेव अर्थः भवतु, विषयत्वेव अर्थः भवतु। तथापि यादृशविशेषण अभेदसम्बन्धेन अथवा यादृशविशेषणस्य यादृशविशेषणविशिष्टः विशेष्यः तत्र ज्ञानार्थकधातुसंहितास्थले विशेष्यतया भासते, शाब्दबोधे विशेष्यतया भासते। यादृशविशेषणविशिष्टः सन् विशेष्यभूतः पदार्थः ज्ञानार्थकधातुयोगे शाब्दबोधे मुख्यविशेषतया भासते। तादृशस्थले धर्मिपारतन्त्रेण तादृशविशेषणस्य धर्मिपारतन्त्रेण तादृशविशेषणस्य ज्ञाने प्रकारतया भावम्। प्रकृते तादृशविशेषणं घटत्वविशिष्टम्, अभेदसम्बन्धेन घटत्वविशिष्टं तादृशविशेषणम् इति स्वीकुर्मः। यत्र क्लेशः नास्ति तद्रीत्या गन्तव्यम्। अयं घटो भासते, तत्र घटः अभेदसम्बन्धेन विशेषणतया मतमिति स्वीकुर्मः प्रथमतः। तत्र महान् दोषः नापतति। घटः यत्र पटत्वेन भासते तत्रापि वदामि अनन्तरमेव उक्तव्यम्। तत्र धर्मिपारतन्त्रेण विशेष्यतया शाब्दबोधे मुख्यविशेषतया भासमानपदार्थविशेषणीभूत विशेषणतापन्न धात्वर्थे अस्य प्रकारतया भावं स्वीकर्तव्यम्। तर्हि किं भवति? घटप्रकारक भासन विशेष्यताश्रयः अयम् इति शाब्दबोधः तत्र वर्तते। अयं कश्चित् नियमः। एवं नियमः उच्यते चेत् भ्रमस्थले किं कुर्मः इति चेत् भ्रमस्थले अभेदसम्बन्धेन यत्र भ्रमः भवति तत्र इयमेव रीतिः वक्तुं शक्यते, कोऽपि क्लेशः नास्ति। परन्तु यत्र भेदसम्बन्धेन भवति, घटः पटत्वेन भाति, अयं पटः इति ज्ञानं, तत्र कथं कर्तव्यम् इति तत्र अयं न्यायः एवमेव सञ्चालनीयः। तत्र इदं स्वारस्यमस्ति। अयं न्यायः किमर्थं कल्पनीयः इति। अस्माकम् इष्टं कृत्वा कल्पयितुं न शक्यते। अयं न्यायः इति न कल्प्यते तर्हि अत्र जायमानस्य शाब्दबोधस्य आहार्यत्वं स्यात्। यदि कुत्रचित् भ्रमः वर्तते, भ्रमस्थले कश्चित् प्रयुङ्क्ते, भ्रमज्ञः कश्चित् प्रयुङ्क्ते अयं घटः भासते इति प्रयुङ्क्ते, तस्य वाक्यस्य प्रामाण्यम् अस्ति चेत् घटत्वविशिष्टाभिन्नः अयं भासनाश्रयः इति भवान् वदति, तर्हि घटत्वविशिष्टाभिन्नत्वं तत्र बाधितं किल। तादृशशाब्दबोधः यदि भवति तर्हि आहार्यत्वापत्ति।
अतः एतादृशस्थले शाब्दबोधः एवमेव वर्णनीयः, अन्या गतिर्न। यदि अयं घटो भासते यदि वाक्यमेव अप्रमाणम् इत्युच्यते तर्हि चिन्ता नास्ति। वाक्यमेव अप्रमाणम् इत्युच्यते, अयं घटत्वेन भासते इत्येव वाक्यं प्रमाणम् इत्येव यदि आग्रहते तर्हि क्लेशः नास्ति। परन्तु इदमपि वाक्यं प्रमाणम् इति वक्तव्यं किल। इदानीम् अत्र प्रयोगः दृश्यते, संविदेव विविधविचित्रभेदः विवर्तते इति प्रयोगः कृतः, इदं वाक्यं प्रमाणं। तर्हि भेदत्वविशिष्टा संवित् भेदत्वविशिष्टा अभेदसम्बन्धेन संविधि अन्वेति, सा संवित् विवर्तते इत्यत्र अन्वेति। विवर्तते इत्यस्य भ्रान्तिनिरूपितविषयताश्रयत्वमर्थः। तत्र भ्रान्त्या इति पदप्रयोगान्तरं पदप्रयोगः कृतः इति कृत्वा विवर्तते इत्यत्र भ्रान्तिपदार्थः त्यज्यते विशिष्टवाचकानाम् इति न्यायेन। तर्हि किं भवति, भ्रान्त्या इत्यत्र अभेदः, भ्रान्त्या इत्यत्र अभेदः निरूपितत्वमर्थः, भ्रान्तिनिरूपितविषयताश्रयः इति शाब्दबोधः वक्तव्यः। तृतीयायाः निरूपितत्वार्थं तु इष्टमेव। एवञ्च भ्रान्तिनिरूपितविषयताश्रयः एतादृशविशिष्टाः सन्तः, संवित् विषयताश्रयः संवित् इति वक्तव्यम्। तत्र कश्चित् प्रश्नः भवितुमर्हति, कुतः अयं क्लेशः भोः, भेदा इत्यस्ति किल, भेदत्वविशिष्टा इत्यस्ति किल, तस्य भेदत्वविशिष्टपदार्थस्य अभेदसम्बन्धावच्छिन्नप्रकारता सम्बन्धेन भ्रान्ता एव अन्वयः उच्यताम्। तत्प्रकारकं भ्रान्तिनिरूपितविषयताश्रयः इति वक्तुं शक्यते किल इति चेत् तथा वक्तुं न शक्यते। इयं तु कारकविभक्तिः, क्रियायामेव अन्वयति। यद्यपि प्रथमा भवति तथापि क्रियायाम् अन्वयः एव उचितः, अन्यत्र अन्वयः वक्तुं न शक्यते। अपि च भेदा इति तु संविद्येव विशेषणम्, नीलमुत्पलम् इत्यादिवत् नीलशब्दस्य इव भेदा इत्यस्य संविद्ये विशेषणत्वं वक्तव्यम्। अतः संविद्ये विशेषणत्वं स्वीकृत्य एतादृशव्युत्पत्त्या अस्माभिः इदानीम् उक्तया व्युत्पत्त्या तत्र अन्वयं निराकृत्य धात्वर्थे अन्वयकथनं युज्यते इति मम भाति। तन्मूलभूत अविद्या निवर्हणाय एवं विवर्तः भवति किल, विवर्तस्य मूलभूताय अविद्या, मूलोच्छेदः इति न भवति तर्हि प्रयोजनं किमपि नास्ति। तत्र अविद्या निवर्हणाय नित्य शुद्ध बुद्ध मुक्त स्वभाव ब्रह्मात्मैकत्व प्रतिपत्तये निवर्हणाय प्रतिपत्तिः अपेक्षिता। नित्य शुद्ध बुद्ध मुक्त इति त्रिषु स्थलेष्वपि भावे कः तादृश मुक्तिस्वरूप बुद्धिस्वरूप शुद्धिस्वरूपं यद् ब्रह्म तादृश ब्रह्मात्मैकत्व विद्या प्रतिपत्तये तादृश ब्रह्मणः जीवात्मनश्च ऐक्यज्ञानार्थं तादृश विद्या प्रतिपत्तये विद्यायाः आत्मैकत्व विद्यायाः लाभाय सर्वे वेदान्ताः आरभ्यन्ते। प्रतिपत्तिशब्दः लाभपरः। तस्मात् अनभियुक्तत्वात् विरोधाश्चात्र कर्मणः तच्चिन्ता वृत्ततानेति वाक्यशेषो मनस्कृतः इति महापूर्वपक्षान्ते तत्त्वटीकाश्लोकः। तस्मात् अनभियुक्तत्वात् विरोधाच्च अत्र कर्मणः, कर्म अनभियुक्तं विरुद्धञ्च तच्चिन्ता वृत्तता न कर्तव्या इति वाक्यशेषः मनस्कृतः नेति वाक्यशेषः मनस्कृतः इति। वाक्यशेषो मनस्कृतः इत्यस्य अर्थः
चिंता वृत्तता न इति मनसि वाक्यशेषः कृतः। वाक्यशेषो मनस्कृतः इत्यस्य अर्थः उपनिषद्वाक्यानि तत्र मनसि स्थापितानि अथवा तच्चिंता वृत्तता न इति लघुसिद्धान्ते उक्तम् इति हेतोः अयं वाक्यशेषः यदप्याहुः इति उक्तः। अत्र यदप्याहुः इति किमर्थम् आरब्धम्? लघुसिद्धान्तः जातः किल, तत्रैव अस्माकं सिद्धान्तः स्फुटीकृतः किल, पुनः इदं सर्वं कुतः आरब्धुं प्रश्नः कश्चित् वर्तते। तत्र भिन्नभिन्नस्थले अद्वैतिभिः तत्र उक्ताः युक्तयः सन्ति, तासां युक्तीनां सङ्ग्रहणं कृत्वा समाधानार्थम् इदम् आरब्धम्। यदि तथा न क्रियते मन्दमतीनां तावत् तत्र किञ्चित् व्यामोहः जायेत। यद्यपि अत्र पूर्ववृत्तत्वं कर्मविचारस्य सिद्धं, तथापि अद्वैतप्रक्रियायाम् ईषदिव प्रारब्धवशात् केषाञ्चित् प्रवेशस्य अभिप्रायः। तदिदम् औपनिषदपरमपुरुषवर्णीयता हेतुगुणविशेषविरहिणाम् अनादिपापवासना दूषिताशेष शेमुषी गणानाम् अधिगतपदवाक्यस्वरूपदत्तयाथाश्च प्रत्यक्षादि सकलप्रमाणवृद्धदैतिकप्रवेदारूढसमीचीन न्यायमार्गाणाम् विकल्पासविविधपुतत्कल्पितमिति न्यायानुगृहीत प्रत्यक्षादि सकलप्रमाणवृद्धयाथात्मविधिः अनादरणीयम् उच्यते। औपनिषदपरमपुरुषवर्णीयता हेतुगुणविशेषविरहिणाम् इदम् अनादरणीयम् इति वदति भगवान्। कैः अनादरणीयम्? न्यायानुगृहीत प्रत्यक्षादि सकल प्रमाणवृत्त याथात्म्य विधिः। न्यायानुगृहीत प्रत्यक्षादि सकल प्रमाणानि यस्तर्केण अनुसन्धत्ते सुखं वेदनेतरः तादृश प्रमाणानां वृत्तम् अस्ति। वृत्तं नाम प्रक्रिया। तस्याः प्रक्रियायाः याथात्म्यं ये जानन्ति, याथात्म्यं ये जानन्ति तैः इदं सर्वम् अनादरणीयम् इत्युक्तम्। तदिदम् अनादरणीयम्। कुतः अनादरणीयम् इति चेत् विकल्प असः विविध कुतर्क कल्पितम् इति। वितर्क किं भवति? विकल्पः। यदि विकल्पः क्रियते चेत् तत् सहत्वं नास्ति। एवम् उच्यते वा? इयमेव शतदूषणी प्रक्रिया। एवं विकल्पः क्रियते चेत् विकल्पकरणकाले एव ज्ञायते इदं सर्वं। तत्र विविध इति, विविध नाम विरुद्धाः विधाः विविधाः। तत्र वेद्यत्वम् उच्यते, अवेद्यत्वम् उच्यते। अवेद्यत्वम् उक्तैव तत्र वेद्यत्वम् अनुमानादिना वेद्यत्वम् उच्यते। कुतर्क कल्क नाम अकारम्। तत्र कुतर्क कल्कशब्दस्य अकारः इत्यर्थः। तत्र विकल्प असः विविध कुतर्क कल्क कल्पितम् इति अस्ति। आचार्याणामभिप्रायः शून्यवादिनः वर्तन्ते किल, तेषां भवतां च कोऽपि भेदः नास्ति। शून्यवादिनां भवतां च को भेदः? अधिकारः अनुपायत्वात् नवादे शून्यवादिनः इति वार्तिकं। तत्र किमपि न स्वीकरोमि इति वदति। किमर्थं वाक्यार्थे आगत्य उपविशति? कश्चित् श्रोतुकामः भवति, कमपि समयबन्धम् अनुसरति चेत् विचारः भवितुमर्हति। बौद्धः भवतु भवान्। तदेव वदति विकल्प असः विविध परस्पर विरुद्ध कुतर्क कल्क नाम तेषां यत् आकारं भवति तत्सर्वं भवता उच्यते।
कल्पितमिति अनादरणीयं कल्पितम् इति हेतोः अनादरणीयम् इत्यर्थः। तत्र कश्चित् तेन पूजायां वा सूत्रमस्ति न्यायमार्गाणाम् अनादरणीयम्। परन्तु मार्गशब्दः तावत् इति नास्ति। राज्ञा मतः राज्ञां मतम् अस्ति किल तत्र षष्ठी भवति। परन्तु अत्र स-शब्दः तेन पूजायाम् इत्यस्ति। अत्र तु अनादरणीयम् इत्यस्ति। तत्रापि निष्ठाप्रत्ययः नास्ति। मार्गाणाम् इत्यत्रापि निष्ठाप्रत्ययः तेषाम् अनादरणीयम् कैः अनादरणीयम् इत्यर्थः। केते तेन इति सूत्रे प्रवर्तते। मार्गाणां कल्पितम् मार्गाणां कल्पितम् तत्र अन्वयः। केते कल्पकाः इति चेत् औपनिषद परमपुरुषवर्णीयता हेतुगुणविशेषविरहिणाम्। अत्र औपनिषद परमपुरुषवर्णीयता हेतुगुणविशेषविरहिणाम् इत्यत्र व्याख्यानं परकालस्वामिभिः अन्यैश्च महद्भिः बहु कृतमस्ति, बहु पराक्रान्तमस्ति। अत्र औपनिषद परमपुरुषः कः? अस्मदाचार्यैः उच्यते पूर्वमेवाहमिहासमिति तत्पुरुषस्य पुरुषत्वं स सहस्रशीर्षा पुरुषः इति आरण्यकं वदति। सर्वेभ्यः पूर्वमहमासम्। पूर्वमेवाहमिहासमिति तत्पुरुषस्य पुरुषत्वं स सहस्रशीर्षा पुरुषः इति भगवान् अत्र तदेव विवक्षति। अत्र औपनिषद परमपुरुषपदे औपनिषद परमपुरुषपदे बृहदारण्यके सयत्पूर्वोऽस्मात् सर्वान् औषध इत्यस्ति। सर्वेभ्यः पूर्वं यः आसीत् सर्वपाप निबर्हणकारी सः परमात्मा इति। सः कः? सः वासुदेवः परमात्मा श्रीहस्पति नारायण। सः औपनिषद परमपुरुषः। तस्य वर्णीयता तेन वर्णीयता हेतुगुणः कश्चित् वर्तते। प्रियतम एव हि वर्णीयो भवति यस्यायं निर्दिश्यते स एवास्य प्रियतमो भवति। अस्माभिः कश्चित् व्याजः कर्तव्यः वर्तते। सः व्याजः क्रियते चेत् सः सिद्धो वर्तते। तत्र संसारतन्त्रवाहित्वात् रक्षापेक्षां प्रतीक्षते इत्यत्र चित्रसारे अस्ति। संसारतन्त्रवाहितः काचित् व्यवस्था संसारे अपेक्षिता। अतः सः प्रतीक्षमाणः वर्तते। यः कोऽपि तत्र हस्तं एवम् उत्थापयति वा अन्येन कारणेन उत्थापयतु एतदर्थमेव उत्थापितः स्वीकृत्य गच्छति इति कश्चित् परिहासः क्रियते। बहु दूरपात् तत्र परमपुरुषवर्णीयता हेतुगुणः भगवती आसक्तिः। सा गुणः येषां नास्ति ते एते अनादिपापवासना दूषित अशेषशेमुषीकाणाम् अनादिपापवासना दूषिता अशेषशेमुषी तादृशः ते। एवम् अस्माभिः कथं ज्ञातम् इदं सर्वं? परमपुरुष वर्णीयता हेतुगुणः नास्ति इति भवता कृतवन्तः ज्ञातम्। पापवासना दूषितशेमुषीकत्वात् ज्ञातम्। पापवासना दूषितशेमुषीकत्वम् अस्ति इति कथं ज्ञातम्? अनधिगतपदवाक्यस्वरूपदत्त याथात्म्य प्रत्यक्षादिसकलप्रमाणवृत्तदैहिकप्रवेता रूपसमीचीन न्यायमार्गाणां तदेव ज्ञातम्। तत्र शास्त्राणि वर्तन्ते। पदशास्त्रं, वाक्यशास्त्रं, अनन्तरं किमस्ति प्रमाणशास्त्रं। तत्र तत्र पदस्वरूपं किं, वाक्यस्वरूपं किं? पदसमूहो वाक्यं। पदमेव विशिष्टार्थं प्रतिपादयति चेत् पदसमूहो वाक्यं विशिष्टार्थं न प्रतिपादयति वा निर्विशेषं प्रतिपादयति कथं वक्तुं शक्यते? तत्त्वमसि इत्यादौ पदस्वरूपं न ज्ञातं, वाक्यस्वरूपं न ज्ञातं, पदार्थ याथात्म्यमपि न ज्ञातं, वाक्यार्थ याथात्म्यमपि न ज्ञातम्। एवञ्च पदशास्त्रे वाक्यशास्त्रे च क्लेशः। प्रत्यक्षादि सकलप्रमाण प्रक्रिया अपि न ज्ञाता।
प्रमाणशास्त्रे क्लेशः प्रमाणभृत्तं किम् तदिति कर्तव्यतारूप समीचीन न्याय न्याय नाम तर्कः इति कर्तव्यता तर्कः अनुग्राहकः भवति तर्कः तत्र सकल प्रमाणवृत्त तदिति कर्तव्यतारूप समीचीन न्याय मार्गाणां समीचीन तत्र समीचीन न्याय मार्गाः तदिति कर्तव्यता प्रमाणवृत्त तदिति कर्तव्यतारूप समीचीन न्याय मार्गाः कैः न अनधिगताः इदं तु अस्माभिः ज्ञायते किल ग्रन्थदर्शनेन तेषां विकल्पाः सः इदं सर्वं एतादृशाः एते इति कथं ज्ञायते विकल्पाः सः विविधकल्पितम् एवं कल्पितम् इति कृत्वा अस्माभिः अनादरणीयम् इति तथा हि तत्र एतानि वाक्यानि भगवता उक्तानि यदि सम्यक् आलोच्यते सम्पूर्णभाष्यम् आगच्छति उपरि महासिद्धान्ते वक्ष्यमाणाः विषयाः सर्वेपि एतेषु वाक्येषु वर्तन्ते सर्वेपि विषयाः महति अस्मिन् वाक्ये महावाक्ये वर्तन्ते महासिद्धान्तपठनानन्तरं तदेव पठ्यते तर्हि तु सर्वं तत्र अस्ति ज्ञातुं शक्यते तथा हि निर्विशेषवस्तुवादिभिः निर्विशेषे वस्तुनि इदं प्रमाणम् इति न शक्यते वक्तुं निर्विशेषवस्तुवादिनः भवन्तः निर्विशेषवस्तुनि इदं प्रमाणम् इति वक्तुं न शक्नुवन्ति कुतः सविशेषवस्तुविषयत्वात् सर्वेषां प्रमाणानां सर्वाणि प्रमाणानि सविशेषवस्तुविषयकाण्येव यस्तु स्वानुभवसिद्ध इति स्वगोष्ठीनिष्ठसमयः सोऽपि आत्मसाक्षिकसविशेष अनुभवादेव निरस्तः सः वदति सर्वाणि प्रमाणानि सविशेषविषयाणि इति भवता उच्यते सर्वाणि प्रमाणानि सविशेषविषयाणि इति वक्तुं न शक्यते स्वप्रकाशं निर्विशेषं चैतन्यम् एव परमार्थम् अन्यत् सर्वं मिथ्या यत् वस्तु वर्तते तत् निर्विशेषम् इति मम अनुभवसिद्धमिदम् इति स्वगोष्ठीनिष्ठसमयः इति परिहासं करोति तत् स्वगोष्ठीनिष्ठसमयः इत्युक्तौ किं भवति स्वगोष्ठ्यां यत्किमपि भवता उच्यते सा परिभाषा भवति मम गृहे अहं मम पुत्रं तत्र विद्वत्प्रवर इत्येव अहम् आह्वयामि इति मया कश्चित् परिभाषा विशेषः कृतः इति मन्यतां लोके सर्वेपि मम पुत्रं विद्वत्प्रवर इति आह्वयेयुः अस्ति स्वगोष्ठीनिष्ठसमयः नाम लौकिकाः ये भवन्ति परीक्षकाः ये भवन्ति तैः नाङ्गीकृताः भवतां समयः लौकिकाः नाम केचित् परीक्षकाः नाम अपरे तत्र वैनयिकं स्वाभाविकं नैसर्गिकं वैनयिकं च बुद्ध्यतिशयं प्राप्ताः परीक्षकाः तथा बुद्ध्यतिशयम् अप्राप्ताः लौकिकाः एते उभयेपि एवं नानुभवन्ति निर्विशेषं वस्तु अस्ति सोऽपि आत्मसाक्षिक सविशेष अनुभवादेव निरस्तः सविशेष अनुभवः एव आत्मसाक्षिकः वर्तते कस्यापि निर्विशेष अनुभवः नास्ति परन्तु इदमहमदर्शम् इति केनचित् विशेषेण विशिष्टविषयत्वात् सर्वेषाम् अनुभवानां सर्वेपि अनुभवाः इदमहम् अदर्शम् इति विशिष्टविषयकाः दृश्यन्ते तथैव भवति अहं घटम् अपश्यम् अहं पटम् अपश्यम् अहं घटं जानामि अहं देवदत्तं पश्यामि देवदत्तं स्मरामि एवं विशिष्टविषयकमेव विशिष्टविषयकमेव अनुभवं सर्वसाक्षिकं मन्यन्ते जनाः
तत्र वदति मया मम अनुभवः सविशेषः इति अनुमानेन स्थाप्यते। अनुमानेन स्थाप्यते इति कश्चित् प्रश्नः। अनुमानेन स्थापनीयं चेदपि हेतुः चैतन्यापेक्षया भिन्नः किल वक्तव्यः, तन्निष्ठो धर्मः तद्भिन्नः किल भविष्यति, पक्षवर्तित्वेन उच्यमानो हेतुः तद्भिन्नः किल भविष्यति इति निरूपयति।